श्रीरामरक्षास्तोत्रम् ओ अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिकऋषिः ऋषिः श्रीसीतारामचन्द्रो देवता अनुष्टुप्छन्दः सीताशक्तिः श्रीमान् हनुमान् कीलकम् श्रीरामचन्द्रपित्यर्थे रामरक्षास्तोत्र जपे विनियोग ध्यान ध्यायेदाजानुबाहु धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासोऽवसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्करु सीता मुखकमलमिलल्लोचनं नीरदावम् नानालङ्कारदीप्तं दधतमुरुजटामण्डलं रामचन्द्रं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं एक पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामुकुटमण्डितं सासितूनधनुर्बाण पाणिं नक्तं चरान्तकम् स्वलीलया जगत्रातुम् आविर्भूतमजं विभुम् रामरक्षां पठेत् प्राज्ञा पापग्निं सर्वकामदाम् मे राघव पातु भालं दशरथात्मज कौसल्येयो दृशौ पातु विश्वामित्र प्रियश्रुती घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधि पातु कण्ठं भरत वन्दितः स्कन्धौ दिव्यायुधः पातु भुजो करो सीतापति पातु हृदयं जामदग्न्यजित् मध्यं पातु खरध्वंसि नाभिं जाम्बवदाशय सुग्रीवेशः कटी पातु सक्थिनी हनुमत्प्रभु पुरु पातु रक्षः कुलविनाशकृ जानुनी सेतुकृत्पातु जङ्घे दशमुखान्तकः पादौ श्रीदः, पातु रामोऽखिलं वपुः एतां राम्बलोपेतां रक्षां यः सुकृतिपठे सचिरायु सुखी पुत्री विजयी विनयी भवे पातालभूतलव्योम, न चारेन द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति राम रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्दति जगच्चैत्रैकमन्त्रेण म्नाभिरक्षितम् यः कण्ठे धारयेतस्य करस्थाः सर्वसिद्धयः वज्रपञ्जरनामेदम् यो रामकवचं स्मरे अव्याहताज्ञः सर्वत्र लभते मङ्गलम् आदिष्टवान्यथा स्वप्ने राम रक्षामिमांहर तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामः कल्पवृक्षाणाम् विरामः सकलापदाम् अभिरामस्त्रिलोकानाम् रामः श्रीमांसनः प्रभो तरुणोरूपसम्पन्नौ सुकुमारो महाबलौ पुण्डरीकविशालाक्षौ चीरकृष्णाजिनाम्बरौ फलमूलशिनो दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानाम् श्रेष्ठौ सर्वधनुष्मताम् रक्षः कुलनिहन्तारौ नो रघुत्तमौ सज्ज धनुषा विशुस्पृशावक्षयाक्षुगणिशङ्गशङ्गिनौ रक्षणाय मम रामलक्ष्मणावग्रतः पथि सदैव गच्छता। सन्नद्धः कवची खड्गी चापबाणधरो युवा मनोरथानाश्च रामः पातु स लक्ष्मणः रामोदाशरथि शूरो लक्ष्मणानुचरो बली काकुस्थ पुरुष पूर्ण कौसल्येयो रघुत्तमः वेदान्तवेद्धो यज्ञेश पुराणपुरुषोत्तम जानकीवल्लभ श्रीमा अप्रमेय पराक्रम इत्येतानि जप नित्यं मद्भक्त श्रद्धयान्वित अश्वमेधाधिकम् पुण्यम् सम्प्राप्नोति न संशय रामम् दुर्वादलश्यामम् पद्माक्षम् पीतवाससं स्तुवन्ती नामभिर्दिव्यै न ते संसारिणो नराः रामम् लक्ष्मणपूर्वजम् रघुवरम् सीतापतिम् सुन्दरम् काकुत्स्थम् करुणार्णवम् गुणनिधिम् विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्ध्यं दशरथनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताय पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम चरणो मनसा स्मरामि श्रीरामचन्द्रचरणो चरणो शिरसा नमामि श्रीरामचन्द्रचरणो शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे राम दयालु नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामी च जनकात्मजा पुरुतो मारुतिर्यस्य तं वन्दे रघुनन्दनम् लोकाभिराममरं राजीवनेत्रं राजीवनेत्रम् रघुवंशनाथम् कारुण्यरूपं करुणाकरन्तम् श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठम् वातात्मजं वानरयूथमुख्यं। श्रीरामदूतं। शरणं प्रपद्ये पूजतम् राम, राम रामेति मधुरम् मधुराक्षरम् आरुह्य कविताशाखाम् वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारम् दातारं सर्वसम्पदाम् लोकाभिरामं श्रीरामम् भूयो भूयो नमाम्यहम् भर्जनम् भवबीजानाम् अर्जनं सुखसम्पदां तर्जनं यमधूतानां राम रामेति गर्जनम् रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचर्चम् रामाय तस्मै नमः रामा नास्ति परायणम् परतरम् रामस्य दासोऽस्म्यहम् रामे चित्तलयः सदा भवतु मे भो राम मामुत्तर श्रीराम रामेति रामेति रमे रामे, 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 रामे मनोरमे सहस्रणाम तत्तुल्यं रामनाम वरानने